ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरतिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायप्रतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकप्रकरणं पठन्तः स्मः, वैदिकीप्रक्रियां पठन्तः स्मः। अत्र षष्ठः अध्यायः प्रचलति। अस्माकं क्रमे द्वितीयः पाठः गतपाठः सम्पन्नः। अस्मिन् पाठे सर्वादौ तावत् भव्यप्रभव्ये च छन्दसि इति सूत्रद्वारा भव्य इति शब्दे प्रभव्य इति शब्दे च यान्तादेशः निपातितः। बिभेत्यस्माद्भय्यः प्रवय्या इति स्त्रियामेव तत्र निपातितम्। प्रवेयम् इत्यन्यत्र छन्दसि किं भेयं प्रवेयं। ततः वार्तिकं पठितं। हृदय्या उपसङ्ख्यानं हृदे भव हृदय्या आपः भवेत् छन्दसि यत्, नाम एतेन अत्र यत् इति भवति इति। भवेत् छन्दे नाम भवार्थकः अत्र यत् प्रत्ययः वर्तते इति। तदनन्तरं प्रकृत्यान्तः पादमव्यपरे इति सूत्रं पठितं। तत्र ऋक्पादमध्यस्थ एङ् प्रकृत्या स्यात् अतिपरे न तु वकारयकारोऽपि न तु वकारयकारपरे अति इति तत्र सूत्रार्थः पठितः। उप्रत्ययान्तो अध्वरम् इति एकम् उदाहरणं, सुजाते अश्वसूनृते इति अपरम्, उभयत्रापि पूर्वरूपं न जातं। ततः अन्तःपादं किम् एतास एते अर्चन्ति इति अन्तःपादविषयः नास्ति इति कृत्वा प्रकृते प्रकृतिभावः अपि न भवति। अव्यपरे किं ते वदन् इति च तत्र अकारात् परतः वकारः भवति इति कृत्वा प्रकृतिभावः अत्र न भवति। ततः अग्रिमं सूत्रं पठितम्। अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्युषु च इति पठितं सूत्रं। नाम अत्र अव्यात् इत्यादयः एते शब्दाः निपातिताः। येषु व्यपरे अपि अति एङ् प्रकृत्या इति सूत्रस्य अर्थः पठितः। वसुभिर्नो अव्यात् मित्रमहो अवद्यात् माशिवासो अवक्रमुः तेनो अव्रत शतधारो अयं मणिः तेनो अवन्तु कुशिकासो अवस्यवः इति इमानि उदाहरणानि दृष्टानि क्रमशः। तत्रोक्तं यद्यपि बह्वृचैः तेनो वन्तु रथतूः सोऽयमागात् तेरुणेभिः इत्यादौ प्रकृतिभावः न क्रियते, तथापि बाहुलकात् समाधेयं प्रातिशाख्ये तु वाचनिक एवायमर्थः इति उक्तम्। ततः अग्रिमं सूत्रं पठितं। यजुष्युरः उरशब्दः एङन्तोति प्रकृत्या यजुषि उरो अन्तरिक्षं यजुषि पादाभावात् अनन्तः पादार्थं वचनम्। एतदर्थमिदं सूत्रम् आरब्धं। प्रकृत्यान्तः पादमव्यपरे इत्यनेनैव सिद्धम् इति कृत्वा अयं योगः व्यर्थः इति न शङ्कनीयम् इति भावः। ततः अग्रे सूत्रं पठितं प्रकृतिभावपरमेव प्रकृतिभावविधायकमेव। आपो जुषाणो वृष्णो वर्षिष्ठेऽम्बेऽम्बाले अम्बिके पूर्वे यजुषि अतिप्रकृत्या के एते शब्दाः इति भावः। आपो अस्मान्मातरः जुषाणो अग्निराज्यस्य वृष्णो अंशुभ्यां वर्षिष्ठे अधिनाके अम्बे अम्बाले अम्बिके। अस्मादेव वचनात् अम्बार्थनद्योर्ह्रस्वः इति
ह्रस्वो न क्व वेदे। ततः अङ्ग इत्यादौ च इति सूत्रं पठितम्। अङ्गशब्दे य एङ् तदादौ च अकारे यः एङ् पूर्वः सः अति प्रकृत्या यजुषि इति सूत्रस्य अर्थः दृष्टः। प्राणो अङ्गे अङ्गे अदीव्यत् इति तत्र उदाहरणं दृष्टम्। उदाहरणे च सूत्रार्थसमन्वयनम् अस्माभिः कृतम्। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। तदादौ अकारे च य एं पूर्व इति अत्रापि पूर्ववत् सम्बन्धः। अतिक्रान्तपरामर्शिना तच्छब्देन इति शब्दार्थमाचष्टे तस्याङ्गशब्दस्य आदिः तदादिस्तद्रूपो यः अकारस्तस्मिन् परे पूर्वः यः एङ्स इत्यर्थः। नन्वत्र चकारः किमर्थं चेत् शृणु। असति चकारे अङ्गशब्दस्य एव एङ् तदादावति परतः प्रकृत्या भवति इत्यर्थः स्यात्। ततश्चाङ्गे अङ्गे इत्यत्रैव स्यात्। अङ्गे अदीव्यदित्यत्र न स्यात्। सति तु तस्मिन् अङ्गशब्दस्य य एङ् यत्र कुत्रचिदिति प्रकृत्या भवति तदादौ चाति परतः यः कश्चिदेङ् स प्रकृत्या भवतीत्ययमर्थो भवति। तेन अङ्गे अङ्गे अदीव्यत् प्राणो अङ्गे इत्युभयत्रापि भवति इति तत्र एतावत्पर्यन्तः व्याख्याभागश्च अस्माभिः अयं पठितः। अयम् अस्माकं क्रमे वैदिकप्रक्रियायाः तत्र षष्ठस्य अध्यायस्य द्वितीयः पाठः सम्पन्नः। गतपाठः प्रवृत्तः अभूत्। अधुना षष्ठस्य अध्यायस्य तृतीयः पाठः अत्र वैदिकप्रक्रियायाम् अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रम् उट्टङ्कितं दृश्यते। अनुदात्ते च कुधपरे इति। तत्र अनुदात्ते इति सप्तम्यन्तं भवति। च इति अव्ययपदं भवति। कुधपरे इति सप्तम्यन्तं भवति। कुश्च धश्च कुधौ कुधौ परौ यस्मात् सः कुधपरः तस्मिन् कुधपरे। तत्र इतरेतरयोगद्वन्द्वकर्भबहुव्रीहिसमासः ज्ञेयः। प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या इत्यनुवर्तते। यजुष्युरः इत्यतः यजुषि एङः पदान्तादति इत्यतः अति इति च एङः इति चापि अनुवर्तते। कुधौ परौ यस्मात् स तथोक्तः इति विग्रह कृत एव। मूले पश्यामः। कवर्गधकारे परे कुश्च धश्च इत्युक्तं खलु। कु इत्यनेन वयं जानीमः कवर्गः गृह्यते। धकार इत्यनेन तु धवर्णः गृह्यते। कवर्गधकारपरे अनुदात्ते अतिपरे। अनुदात्तः अकारः परतः तादृशः अपेक्षितः। कस्मात् एङः परतः। कः अपेक्षितः? अनुदात्तः अकारः अपेक्षितः। तस्मादपि परतः कः अपेक्षितः इति चेत् कवर्गः वा धकारो वा। कवर्गधकारे परे इत्युक्तं खलु। एङ् यः वर्तते तस्य प्रकृतिभावः भवति यजुषी। अतः यजुर्वेदे एतादृशं व्यवस्थां पश्यन् भगवान् पाणिनिः एतं नियमं कृतवान्। एतत् सूत्रं रचितवान्। व्याख्यातः किं कथयति? धकारे अकार उच्चारणार्थः। अग्निरिति मूले उदाहरणं दृश्यते खलु। अयंसो अग्निः। तर्हि अत्र सो इत्यत्र एङ् अस्ति। ततः परतः तादृशः अकारः अस्ति यस्मादपि परतः कवर्गः अस्ति गकारः अग्नि इति शब्दे खलु। व्याख्यातः वदति अग्निशब्दः अङ्गेर्निर्नलोपश्च इति निप्रत्ययान्तः अन्तोदात्तः। अध्वरशब्दः प्रातिपदिकस्वरेण अन्तोदात्तः। अग्रिम उदाहरणे कथयति। अन्तोदात्तः वर्तते। अन्तोदात्तत्वं चेत् तर्हि तस्य अकारस्य अनुदात्तत्वमेव लभ्यते। सा च व्यवस्था अग्रे ज्ञास्यते। अतः
सो अयं सो अध्वरः। अध्वरशब्दः प्रातिपदिकस्वरेण अन्तोदात्तः। अपि च किमुक्तम् प्रत्ययान्तः अन्तोदात्तः। अग्निशब्दः अपि अन्तोदात्तः, अध्वरशब्दोऽपि अन्तोदात्तः इति उच्यमानं वर्तते प्रकृते। अतः अयम् अकारः अनुदात्तः प्रकृते लब्धः भवति इति भावः। सम्यक्। अतः नाम यानि यानि निमित्तानि अपेक्षितानि सन्ति तानि सर्वाणि अत्र प्राप्यन्ते इति भावः। विस्तरेण स्वरव्यवस्था तु अस्माभिः अग्रे द्रक्ष्यते, पठिष्यते। एवं किल। ततः अग्रे किमस्ति? अनुदात्ते किम् अधोऽग्रे रुद्रे। अत्र परतः अग्रे इत्यस्य यः अकारः अस्ति सः अनुदात्तः नास्ति इति कृत्वा प्रकृते अयं प्रकृतिभावः न भवति। तदेव कथयनस्ति अग्रशब्दः आद्युदात्तः। तत्र व्याख्याता कथयति आद्युदात्त इति ऋजेन्द्र इत्यादि उणादिसूत्रेण निपातितः। इदञ्च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। कः? अग्रशब्दः आद्युदात्तः। सम्यक्। एवं ततः कुतः परे किं सोऽयमग्निमतः। सोऽयम् अत्र पूर्वरूपम् अस्ति। सो अयम्। अत्र अकारात् परतः कवर्गस्य वर्णः नास्ति, न च धकारः अस्ति। अत्र तु अकारात् परतः यकारः अस्ति। तस्य यकारस्य तु कवर्गे अन्तर्भावः न भवति, अपि च तत्र धकारे च नान्तर्भवति। एवं किल इत्यस्ति। इति एतत् सूत्रगतः एतावान् विशेषः भवति। अग्रिमं सूत्रं पठामि। अग्रे सूत्रं भवति व्याख्यात्रा अग्रिमं सूत्रं त्यक्तम् इति भाति। मूले पश्यामः। तत्र अवपथासि च इति दृश्यते सूत्रम्। तत्र अवपथासि इति अवपथास् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। गतसूत्रात् साक्षात् अग्रिमम् अव्यवहितम् इदं सूत्रं भवति। समीचीनम्। अनुदात्ते च कुतः परे इत्यतः अनुदात्ते प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या यजुष्युरः इत्यतः यजुषि एङः पदान्तादति इत्यतः एङः इति अति इति च पदम् अनुवर्तते। सूत्रार्थः द्रष्टव्यः। अनुदात्ते अकारादौ अवपथाः शब्दे यजुषि एङ् प्रकृत्या। सम्यक्। नाम अनुदात्ते अकार तादृशः अवपथास् शब्दः परतः अपेक्षितः यः अनुदात्तादिः भवति, यस्मिन् अकारः अनुदात्तः भवति। तादृशशब्दे यजुषि नाम यजुर्वेदे यः एङ् तस्य प्रकृतिभावः भवति। प्रकृतिभावं सः शब्दः प्राप्नोति इति भावः। उदाहरणं त्रिरुद्रेभ्यो अवपथाः। एवं खलु। तर्हि त्रिरुद्रेभ्यो इति रुद्रेभ्यो इति ओ इति ओकारः। एवं खलु। ऋत्वम् उक्त्वा ऋत्वोत्वादिकं कृत्वा लब्धः ओकारः। तस्मात् परतः अवपथः इति शब्दस्य अकारः अनुदात्तः वर्तते इति कृत्वा प्रकृतिभावः भवति। वपे स्थासि लङि किम् अवपथाः। अवपथः नाम तत्र लङि अडागमः भवति खलु। तिङदिङः इत्यनुदात्तत्वं। तिङदिङः इति व्यवस्था पठनीया अस्ति। एतेन अनुदात्तत्वं भवति इति भावः। अतः सः पठिष्यमाणा एषा व्यवस्था अत्र ईषत् स्मारिता। अनुदात्ते किम् अनुदात्तः अकारः एव परतः अपेक्षितः। यदि अनुदात्तः नास्ति तर्हि न। तर्हि तादृशं किम् उदाहरणं कथयति अग्रे। यद्रुद्रेभ्यो वपथाः। अत्र अवपथः इति शब्दस्य अकारः अनुदात्तः नास्ति इति कृत्वा प्रकृतिभावः न भवति, पूर्वरूपमेव भवति इति भावः।
निपातैर्यद्यति इति निघातो न नाम एतेन निघातस्वरः नाम अनुदात्तस्वरः प्रकृते न भवति इति। एषापि व्यवस्था विस्तरेण अग्रे पठनीया अस्ति। सम्यक्। इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रमधुना पठामः। तत्र व्याख्याता इङ्गितं करोति आङो। मूलं पश्यामश्चेत् आङो नुनासिकश्छन्दसि इति दृश्यते सूत्रम्। एवं तत्र सूत्रे आङः इति षष्ठ्यन्तं भवति। अनुनासिकः इति तु प्रथमाविभक्तेः एकवचनान्तं भवति। छन्दसि इति सप्तम्यन्तं भवति। प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या इको यणचि इत्यतः अचि मध्ये अस्ति खलु सूत्रं संहितायाम् इति च अधिकारः प्रकृते वर्तते। किमुच्यते? मूले सूत्रार्थः द्रष्टव्यः। आङः अचि परे अनुनासिकः स्यात् स च प्रकृत्या नाम आङः परतः यदि अच् भवति, आङः अचि परे कश्चन अनुनासिकः यदि अस्ति तर्हि तस्य आङः परतः सः अनुनासिकः नैव, आङः अचि परे अनुनासिकः स्यात्, अनुनासिकविधानं भवति वा न वा? आङ् इति यः आकारः खलु, आङः यः आकारः, सः आकारः अनुनासिकाकारत्वेन भवति, एवं खलु? अपि च तस्य प्रकृतिभावः अपि भवति। कार्यद्वयमत्र उच्यते। व्याख्याता कथयति आङ् इति निद्विशिष्ट आकारः गृह्यते यः ईषदर्थे क्रियायोगे मर्यादा विविधौ च यः एतमातङ्गितं विद्याद्वाक्यस्मरणयोरङितु इत्यनेन लक्षितः। सम्यक्। यद्यपि तर्हि अस्तु इति तु एतेन उक्तं, नाम निदेव आकारः अत्र अपेक्षितः आङः इत्यनेन। साक्षात् सूत्रे उक्तमपि अस्ति खलु आङः अनुनासिकश्छन्दसि। उदाहरणं पश्यामः। अभ्र आ अपः इत्यस्ति उदाहरणम्। अत्र यः आ अस्ति सः आ तस्य अत्र अनुनासिकत्वमपि प्रकृतसूत्रेण भवति, अपि च प्रकृतिभावोऽपि भवति। अभ्र आ अपः इत्येव भवति इति भावः। गभीर उग्रपुत्रे इत्यत्रापि तथैव गभीर उग्रपुत्र नाम आ इति आङः आ इति अस्ति, तस्य प्रकृतिभावः अनुनासिकत्वं च प्रकृते अस्माभिः बोध्यं भवति। सम्यक्। अग्रे कथयति यद्यपि अभ्र अप इत्यत्र प्रथमम् उदाहरणम् इति मूले अस्ति। अभ्र अप आकारः न ईषदर्थादिचतुष्टयवृत्तिः। ये भाष्यश्लोके ईषदर्थादयः परिगणिताः, एवं खलु? तत्र सन्धिप्रकरणे अस्माभिः एतस्य श्लोकस्य चिन्तनं कृतम् आसीत्। उ उन्दर निपात एका जनाङ् इ इन्द्रः उ उमेशः निपात एका जनाङ् इत्यत्र चर्चितमासीत्। अतः भवन्तः अस्य परिचयम् आवहन्ति इति अहं विश्वसिमि। किं कथयति? यद्यपि अभ्र अप इत्यत्र आकारो न ईषदर्थादिचतुष्टयवृत्तिः सप्तम्यर्थद्योतकत्वात्, तथापि वाक्यसमरणयोर्ङित् इत्यत्रैव तात्पर्यम्, अन्यत्र सर्वत्राङ् ङिद् वेदितव्यः। एवं तावत् भाष्ये स्थितं। नाम एवं तत्र भाष्ये एवं विचारः क्रियते। अस्तु, कश्चन पूर्वपक्षः अत्र उद्भावितः, तस्य समाधानम् उक्तम् अस्ति। तत्र निपात एका जनाङ् इत्यत्र त्यं विषयं यदि सम्यक्तया स्मरामः तर्हि व्याख्यातुः एतत् पङ्क्तिद्वयस्य अवगमने साहाय्यं भवति अथवा सरलता भवति। अभ्र अप इति उदाहरणं। सप्तम्यर्थद्योतकोत्राङ् उपदेशे अनुनासिकः इति संज्ञा तु न उपदेशग्रहणात्, एवं खलु? इति अत्र कश्चन विशेषः अयम् उक्तः। इदानीम्
अत्र किञ्चन वार्तिकं पठ्यते, तद्वार्तिकस्य विषये अपि चर्चां कुर्मः। वार्तिकविषये व्याख्यात्रा तु चर्चा न कृता, वयं पश्यामः। तत्र कथयति, आम्, ईशा अक्षादीनां छन्दसि प्रकृतिभावो वक्तव्यः। स्पष्टः खलु विषयः। ईशा अक्षा इत्यादयः केचन शब्दाः वर्तन्ते। एतेषां शब्दानां छन्दसि अर्थात् वेदे प्रकृतिभावः वक्तव्यः। यदि क्वापि किमपि सन्धिकार्यं प्राप्यमाणं भवति तन्न कर्तव्यम् इति भावः। सम्यक्। तत्र किमुदाहरणम्? ईशा अक्षो हिरण्ययः। ईशा अक्षादिनमो, ईशा अक्ष इति एकः एव शब्दः प्रकृते गृहीतः वर्तते। नाम ईशा अक्षादिः कश्चन गणः प्रयोगं दृष्ट्वा अस्माभिः कर्तव्यः इति भावः। ईशा अक्षो हिरण्यः, नाम अन्यथा ईशाक्षो हिरण्यः इति भवति स्म इति भावः। सम्यक्। वेदे एव एषा व्यवस्था। ज्या इयम्, अन्यथा ज्येयम् इति भवति स्म। पूषा अविष्टु, अन्यथा पूषाविष्टु इति भवति स्म इति भावः। अतः प्रकृतप्रयोगे तत्र प्रकृतिभावः एव सर्वत्र कर्तव्यः, सन्धिः न कर्तव्यः। अतः ईशाक्षादिः अपि कश्चन गणः अत्र वार्तिककृता उच्यते। यत्र वयं वेदे दृष्टं प्रकृतिभावम् अन्तर्भावयितुं शक्नुमः, तादृशाः प्रयोगाः अस्मिन् गणे अन्तर्भावयितुं शक्यन्ते इति भावः। समीचीनम्। इति एतद्वार्तिकगतः कश्चन विशेषः भवति। इदानीम् अत्र अग्रिमं सूत्रं वयं पठामः। तत्सूत्रं भवति एवं। व्याख्यात्रा सूत्रं प्रति इङ्गितं क्रियते स्यश्छन्दसि इत्युक्त्वा। मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते स्यश्छन्दसि बहुलम् इति। तत्र स्यः इति प्रथमा विभक्तिः भवति। तत्र मूले कथ्यते स्य इति त्यद् इत्येतस्य। तत्र मम सविधे पाठः ईषल्लुप्तः अस्ति। त्यद् इत्येतस्य, ततः अग्रे पाठः अस्ति अत्र प्रथमान्तस्य अनुकरणम्। प्रथमान्तस्य अनुकरणं किं? स्य इति। त्यद् इति शब्दस्य तत्र प्रथमाविभक्तेः एकवचने स्यः इति भवति खलु, तदोः सावनन्त्ययोः इति अस्ति सूत्रे इति भावः। अपि च एषा षष्ठ्यर्थे प्रथमा व्यत्ययेन। छन्दसि इति सप्तम्यन्तं, बहुलमिति प्रथमान्तम्। प्रकृते सुपां सुलुक् इति लुप्तषष्ठीकं सुपां सुलुक् नाम स्य, ओहो तथा न, स्य इत्यत्र वस्तुतः षष्ठी अस्ति, तस्याः षष्ठ्याः लोपः जातः अस्ति इति एषः कथयति। परन्तु तथा नास्ति खलु। स्यश्छन्दसि इत्यत्र तु स्यः इत्यत्र स्यच्छन्दसि इति नास्ति खलु सूत्रं। सूत्रं तु किमस्ति? स्यश्छन्दसि। अतः प्रकृते सुपां सुलुक् इत्यस्य तु विषये एव नास्ति। अतः विभक्तिः दृश्यते खलु, प्रथमा दृश्यमाना अस्ति। अतः वस्तुतः अत्र व्यत्ययेन षष्ठ्यर्थे प्रथमा इति वक्तव्यम् इति वक्तुम् एव उचितम्। अतः सुपां सुलुक् इति लुप्तषष्ठीकमिति यदुच्यमानं वर्तते इति केन अभिप्रायेण उक्तं स्यात् इति चेत्, तेन प्रकृते स्यः इति प्रथमान्तस्य अनुकरणत्वेन अत्र शब्दः पठ्यमानः वर्तते। निष्पन्नं पदमत्र अनुकृतं वर्तते। तस्मात् निष्पन्नादपि पदात् अनुकृतात् या षष्ठी तस्याः लुक् इति व्याख्यातुः अभिप्रायः इति अहं चिन्तयामि। सम्यक्। प्रकृते एतत् तदो सुलोपो गौरवणीयसमासे हलित्यतः सुलोपः हलि इति च अनुवर्तते। सूत्रस्य अर्थं पश्यामः मूले। स्य इत्यस्य सोर्लोपः स्याद्धलि, तावदेव। एषस्य भानुः, एषस्य इति व्याख्याता कथयति
एतद् अस्त्यदश्च एतत् अस्ति अदश्च त्यदाद्यत्वं नाम त्यदादिनामः इत्यनेन त्यदाद्यत्वं तदोस्ससावनन्त्येव इति सः। एवं खलु। वस्तुतः सः इति शब्दः न साध्यमानः वर्तते। शब्दः कः? स्यः इति साध्यमानः वर्तते। एतदः त्यदश्च क्षन्तव्यं, मया पूर्वं सम्यक् न पठितम्। एतद् अस्ति अदश्च इति पठन् अस्मि अहं, तथा न पठनीयं, दोषः। एवं खलु। एतदः त्यदश्च परस्य सोः, नाम एतदिति शब्दात् त्यद् इति शब्दात् च परतः यः सुप्रत्ययः तस्य लोपः। एकक्षणं पुनः प्राक्तनपङ्क्तिं गच्छामि। एतदः त्यदश्च तदाद्यत्वम्। एवं खलु। क्व उदाहरणे एष स्यः तदौ सस्सावनन्त्ययोः इति सूत्रम् अस्माकं सुपरिचितम्। इति सः नाम एतेन सत्वं भवति, सकारादेशः तकारस्य स्थाने भवति इति भावः। सम्यक्। एतदः त्यदः च परस्य सोः एतत्तदोः सुलोपो कोर्णयसमासे हलि इति स्यश्छन्दसि इति च लोपः। न एष इत्यत्र यः सुप्रत्ययः न श्रूयमाणः वर्तते तस्य तु लोपः एतत्तदोः सुलोपो कोर्णयसमासे हलि इत्यनेन। त्यच्छब्दः एतत्तदोः नान्तर्भवति खलु। अतः ततः परतः विद्यमानस्य सोर्लोपार्थम् इदं सूत्रं किम्? स्यश्छन्दसि बहुलम्। अतः एतेन लोपः भवति स्यः भानुः इति तत्र उदाह्रियते। स्यः भानुः इति विशेषः अत्र वर्तते। इदानीम् अग्रिमं सूत्रम् अत्र पठामः। व्याख्याता सूत्रं प्रति इङ्गितं करोति। ह्रस्वात् मूले पश्यामश्चेत् ह्रस्वात् चन्द्रोत्तरपदे मन्त्रे इति दृश्यते सूत्रम्। सूत्रस्य पदविभागं कुर्मः यदि ह्रस्वात् इति पञ्चम्यन्तं भवति, चन्द्रोत्तरपदे इति सप्तम्यन्तं भवति, मन्त्रे इत्यपि सप्तम्यन्तं पदं भवति। तत्र क्षन्तव्यः। चन्द्रोत्तरपदे इत्यस्य विग्रहः चन्द्र उत्तरपदं यस्य, नाम चन्द्र इति शब्दः उत्तरपदं यस्य तच्चन्द्रोत्तरपदं, तस्मिन् चन्द्रोत्तरपदे इत्येवं विग्रहः उच्यते। सम्यक्। तत्र सूत्रार्थः द्रष्टव्यः। तदर्थमत्र किं अनुवर्तते इति द्रष्टव्यं। सुट्कात् पूर्वः इत्यतः सुडित्यनुवर्तते। अतः सूत्रार्थः मूले दृश्यताम्। ततः पूर्वं व्याख्याता किं कथयन् अस्ति इति पश्यामः। चन्द्रशब्दे उत्तरपदे एवं खलु ह्रस्वात् परः सुडागमः भवति। स च भवन् चन्द्रशब्दस्य एव उभयनिर्देशे पञ्चमे बलीयां नित्याशयेनाः चन्द्रशब्दस्य उत्तरपदस्येति मूले पश्यन्तु। ह्रस्वात् परस्य नाम ह्रस्वात् परतः अपेक्षितः कः? चन्द्रशब्दस्य उत्तरपदस्य सुडागमः स्यान् मन्त्रे। सम्यक्। हरिश्चन्द्रो मरुद्गणः इति सुश्चन्द्रदस्म। सुडागमस्य व्याख्याता किं कथयति पश्यामः। सुडागमः स्यादिति तत्र सुट्कात् पूर्वः इत्यतः सुडित्यनुवर्तनात्। तर्हि हरिश्चन्द्रो मरुद्गणः, ह्रस्वात् परतः चन्द्रशब्दः अस्ति, तस्य सुडागमः। हरि स चन्द्रः, श्चुत्वेन तस्य सकारस्य चकारः भवति। हरिश्चन्द्रो मरुद्गणः इति सिद्ध्यति। सुश्चन्द्रः सुश्चन्द्रदस्म इत्यपि वेदभागविशेषः एव अयमपि। सुश्चन्द्रदस्मु इति अस्ति वस्तु, दस्मु इत्यपि पाठः दृश्यते।
तत्रापि सु इत्यत्र ह्रस्वः वर्तते उकारः, ततः परतः चन्द्र इति शब्दः, तस्य सुडागमः भवति, सन्धिकार्यं कृत्वा नामश्चुत्वं कृत्वा सुश्चन्द्र इति जायते। समीचीनम्। इति प्रथमपादस्य इमानि सूत्राणि एतावता उक्तानि सन्ति। अग्रे पश्यामः। तृतीयं पादम् अधुना प्रविशति ग्रन्थकारः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। पितरा मूलं पश्यामश्चेत् सूत्रं दृश्यते। पितरा मातरा च छन्दसि इत्यस्ति। तत्र पितरा मातरा, पिता च माता च इति अत्र द्वन्द्वे विग्रहः द्रष्टव्यः। च इति अव्ययपदं छन्दसि इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। कः प्रसङ्गः? तत्र मूले कथयति किं? द्वन्द्वे निपातः। पितरा मातरा च, मूले उदाहरणं दत्तं खलु, किम्? आमागन्ता पितरा मातरा च। व्याख्याता कथयति पूर्वदस्य राङादेशो निपात्यते। तत्र लेखनदोषः अस्ति। पूर्व एतदनन्तरं प इत्यपि लेखनीयः। पूर्वपदस्य आङादेशः निपात्यते, न तच्च अन्त्यस्य स्थाने एव भवति। आ तर्हि पितृ इति अस्ति खलु, पितृ आ, वस्तुतः आङ् इति एषः कथ्यते, परन्तु क्वचित् टीकासु अन्यत्र आनङ् इत्यपि दृश्यते। तथा चेत् नाम अत्र मातृ च माता च पिता च इति वस्तुतः विग्रहः। अत्र पितृशब्दस्य पूर्वनिपातः अपि अवगन्तव्यः। अतः पितरा नाम तत्र एवं रीत्या अस्य शब्दस्य यदि पितृ इति मूलशब्दः अस्ति तर्हि पश्यन्तु, पितरा नाम अत्र ऋ इति यः वर्णः वर्तते तस्य रेफः जायते, ततः अग्रे आ इत्यपि प्रकृते आगच्छति। अत एव खलु पितरा इति जायते। पितरा मातरौ इति वस्तुतः भवतः, परन्तु प्रकृते मातरौ इत्यत्र यः औकारः वर्तते तस्य औकारस्य स्थाने अपि प्रकृते एतेनैव सूत्रेण आत्वं निपात्यते। अतः पितरा मातरा इति विशिष्टा एषा काचित् व्यवस्था अत्र अवगन्तव्या। निपातनवशादेव इदं भवति। अग्रे किं कथयति व्याख्याता? उत्तरपदे तु सुपांसुलु पूर्वसवर्णाच्छेया डाडया जालः इत्यादिना विभक्तेः आकारादेशः, नाम औ इति अस्ति खलु, तस्य औकारस्य स्थाने आकारादेशः। परन्तु किम् उक्तवान्? पूर्वपदस्य आङादेशः। पूर्वपदस्य आङादेशः यदि क्रियते तर्हि वस्तुतः पूर्वपदं किमस्ति? पितृ अस्ति, तस्य आङः आ इत्यपि अवशिष्टः यदि, तर्हि पितृ आ इत्यवस्थायां तत्र ऋवर्णस्य रेफविधानम् अत्र द्रष्टव्यम्, अन्यथा गुणः स्यात् खलु, पित्रा इति स्यात्। यथा तृतीयाविभक्तेः एकवचने भवति। ऋवर्णस्य अचिरऋतः इति प्रवर्तते वा इति द्रष्टव्यं। तद्वा अत्र द्रष्टव्यं यदि व्याख्यातुः अनुसारं गच्छामः, एवं खलु। ततः अग्रे किम् उक्तवान्? उत्तरपदे तु नाम पितृ इति शब्दः वस्तुतः मातृ इति शब्दः उत्तरपदत्वेन भवति। तर्हि मातृ औ इति भवति खलु, कथयति स्वां सुलुक् इत्यादिना विभक्तेः आकारादेशः। तर्हि ऋतोङ्गि सर्वनामस्थाने इति गुणः, तेन गुणः भवति। ओ तर्हि गुणः उभयत्रापि भवति वा इति? सत्यं। पितर आ, एवमेवं। तथा चेत् पितर आ पितरा, सत्यम्, एतेनैव गुणः अवगन्तव्यः। मातृ आ इति चेत् उभयत्रापि तर्हि ऋतोङ्गि सर्वनामस्थाने इत्यनेन गुणः वक्तव्यः। अचिरऋतः इत्यादि कल्पना या मया कृता सा त्याज्या। व्याख्यात्र स्पष्टमेव उक्तं वर्तते। चाद् विपरीतमपि इति मूले कथयति। न मातरा पितरा नु चिदिष्टौ
इति अस्ति। पितरा मातरा इत्यपि भवति, मातरा पितरा इत्यपि भवति इति भावः। पूर्वं पठितं सूत्रमत्र समार्यमाणं वर्तते। समानस्य स स्यादिति मूलसूत्रं पश्यामः। समानस्य छन्दस्य मूर्धप्रभृत्युदर्गेषु किमुक्तवान्? समानस्य सः स्यात्, नाम समान इति शब्दस्य स्थाने स इति आदेशः भवति कदा? मूर्धादिभिन्ने उत्तरपदे, अमूर्धप्रभृत्युदर्गेषु। इदानीम् उत्तरपदप्रपञ्चे उत्तरपदविधानमस्ति खलु, तृतीयपादे तत्र स्मः। किमुदाह्रियते? सगर्भ्यः। व्याख्याता वदति सहस्य सः इत्यतः स इत्यनुवर्तते, तच्च पूर्वमस्माभिः पठितमस्ति। सगर्भ्यः कथं विग्रहः? समानः गर्भः सगर्भः, तत्र भवः सगर्भ्यः, सगर्भसयूथसनुताद्यते इति यत् प्रत्ययः कस्मात्? सगर्भशब्दात्। समानशब्दस्य तु स इति आदेशः प्रकृतसूत्रेण इत्यस्ति। अमूर्धेत्यादि इत्यादिकिं समानमूर्धा, नाम सूत्रस्य अत्र दलकृत्यम् उच्यमानं वर्तते। न मूर्धा इत्यादिकम् उक्तं खलु मूले, समानमूर्धा। अत्र समानस्य स इति न भवति। समानप्रभृतयः, अत्रापि समान इत्यस्य स इति न भवति। समानोदर्काः इत्यत्रापि समान इत्यस्य स इति न भवति। अतः पूर्वं पठितसूत्रसम्बद्धानि प्रत्युदाहरणानि अत्र ग्रन्थकर्त्रा चर्चितानि इत्यस्ति विशेषः। अत्र अधुना अग्रे वार्तिकं वर्तते, तद्द्रष्टव्यम्। छन्दसि स्त्रियाम् इति व्याख्याता इङ्गितं करोति। मूलं पश्यामश्चेत् छन्दसि स्त्रियां बहुलम् इत्यस्ति। तत्र नाम हलन्तपुल्लिङ्गप्रकरणे एकं सूत्रं खलु पठितम् अस्माभिः। विश्वग्देवयोश्च टेरद्यञ्चतावप्रत्यये। सम्यक्। तस्मात् सूत्रात् तत्र प्रकृते अनुवर्तनं भवति। तस्य सूत्रस्य कः अर्थः आसीत्? अनयोः नाम विश्वग्देवयोः सर्वनाम्नश्च टेः अद्र्यादेशः स्यात् अप्रत्यान्ते अञ्चतु परतः। सम्यक्, तदत्र समर्थव्यम्। तत्र व्याख्याता अपि कथयति विश्वग्देवयोः इति सर्वनाम्नोऽप्युपलक्षणं बहुलग्रहणात् क्वचिन्न भवति। अस्तु, परन्तु मूले पश्यामः विश्वग्देवयोश्च अद्र्यादेशः इति कथयति। वार्तिकस्य अयमर्थः उच्यमानं वर्तते। छन्दसि स्त्रियां बहुलं नाम विश्वग् अपि च देव इति यौ शब्दौ स्तः, अपि च सर्वनामशब्दाः ये वर्तन्ते तेषां टिसंज्ञकस्य भागस्य स्थाने बहुलम् अद्रि इति आदेशः भवति। एवं खलु? तत्र अञ्चतौ अप्रत्यये अविद्यमानः प्रत्ययः अन्ते भवेत्, एतादृशः अञ्च धातुः यदि परतः भवति तदा स्त्रीलिङ्गे छन्दसः विषये च गम्यमानः इति आहत्य अस्य वार्तिकस्य अर्थः अत्र एवं ज्ञातुं शक्यते। सम्यक्। किमुदाहरणं? तत्र ततः पूर्वं व्याख्यात्रा तु उक्तमेव बहुलग्रहणात् क्वचिन्न भवति। विश्वाची देवद्रीचीति मूले उक्तं खलु, विश्वाची च घृताची च इति उदाहरणमादौ पश्यामः। विश्वाची च घृताची च विश्वम् अञ्चति इति विग्रहः भवति। विश्वम् अञ्च अनिदितां हलुवधायाक्नित्यनेन तत्र आदौ क्विन् प्रत्ययः अत्र भवति, तस्य सर्वलोपः भवति। ततः अनिदितां हलुवधायाक्नित्यनेन नकारस्य लोपः विश्वाच् इति जायते। ततः विश्वग्देवयोश्च टेरद्रञ्चतावप्रत्यय इत्यनेन सूत्रेण विश्वशब्दे यः टिभागः अद्रि आदेशः, तस्य विश्वशब्दस्य टिभागः तस्य अद्रि इति आदेशः प्राप्तः। परन्तु छन्दसि स्त्रियां बहुलम् इति वार्तिकानुसारेण
तत्र बहुलग्रहणं कृतं खलु। अत्र अद्रि इति आदेशस्य प्रवृत्तिर्न भवति। ततः उगितश्च इत्यनेन ङीपि सति विश्वाची इति रूपं सिद्धं भवति। तर्हि प्रवृत्तिः कुत्र भवति? तदर्थमग्रिमम् उदाहरणमस्ति खलु। किं? घृताचि इत्यत्रापि तथैव घृतम् अञ्चति, घृताचि, घृत अच्। परन्तु तत्र विश्वाच् इति कथं साधिनं? विश्व अच् अच् इति आसीत् खलु। आम्, विश्वच् सवर्णदीर्घः भवति तावदेव। एवमेव घृताचि, घृत अच्, घृत अच् इत्यत्रापि प्रकृतवार्तिके बहुलग्रहणसामर्थ्यात् घृत् इति शब्दस्य अन्ते अद्र्यादेशः न भवति इति भावः। तत्र क्व भवति इति चेत् तदर्थमग्रिमम् उदाहरणं द्रष्टव्यं। देवद्रीचिन्नयत देवयन्तः इत्यस्ति। देवद्रीचिन्नयत देवयन्तः, देवद्रीचि इति व्याख्याता कथयति। विश्वम् अञ्चति इति देवान् अञ्चति इति क्विन् इति तु विश्वाचि इत्येतस्मिन् विषये उक्तवान्। देवान् अञ्चति इति देवद्रीचिम् इति विषये क्विन् भवति इति द्रष्टव्यम्। उगितश्चिति ङि, अचः इत्यकारलोपः, चौ इति दीर्घत्वम्। अत्र विश्वग्देवयोरद्र्यादेशः प्राप्तः बाहुलकान्न। विश्वम् अञ्चति इति देवान् अञ्चति, देवान् अञ्चति इति वस्तुतः घृतम् अञ्चति इति वक्तव्यम् एतेन। देवान् अञ्चति इति तु देवद्रीचि इत्यत्र खलु अयं विषयः, न वा? अतः किञ्चित् अत्र मिश्रणं जातं व्याख्यातुः इति मम भाति। देवद्रीचि इत्यत्र अद्रि आदेशः भवति एव खलु, देवम् अञ्चति। तर्हि देव अञ्च न लोपः अनिसाम् इत्यादिना, देवाच् इति जायते। छन्दसि स्त्रियां बहुनिति वार्तिकेन विश्वदेवयोष्टेरद्रञ्चदा प्रत्ययति सूत्रेण देवशब्दस्य प्रकृते टी इत्यस्य अद्रि इति आदेशः भवति। अतः प्रवृत्तिः भवति। अतः देवद्रि अच्, देवद्र्यच्, एवं खलु। ततः देवद्र्यच् स्त्रीत्वविवक्षायां ङीप्, देवद्र्यच् ई, एवं खलु। ततः अचः इत्यनेन अकारलोपः भवति। देव अकारस्य देव द्र्यच, एवं खलु। नाम धातोः अकारस्य लोपः भवति। देवद्रि शब्दस्य इकारः तु तथैव तिष्ठति। देवद्रि ई सवर्णदीर्घ देवद्री, एवं खलु। चौ इत्यनेन तत्र दीर्घः भवति। एषा सर्वापि प्रक्रिया शब्दाधिकारे पठिता अस्ति। देवद्रीचि, देवद्रीचि इति तत्र उदाहरणं सिद्धं भवति। देवद्रीचिन्नयत देवयन्तः। अतः व्याख्यात्रा यद् उक्तं खलु, किं विश्वमञ्चति इति देवानञ्चति घृतमञ्चति इति वक्तव्यं वस्तुतः तेन तत्र, यतः विश्वाचि घृताचि इति पूर्वं सिद्धमस्ति खलु मूले। क्वचिच्च भवतीत्याह कद्रीचीति, कद्रीचीति, कद्रीचि इत्येव भवति इति नास्ति खलु। देवद्रीचि इत्यत्रापि भवति खलु, तच्च अस्माभिः उक्तमेव, वा न वा? अतः व्याख्यातुः अत्र विषयः ईषत् भ्रान्त्यै अस्ति इति मम भाति। मम अवगमने यदि न्यूनता स्यात् तर्हि भवद्भिरेव द्रष्टव्यं, भवद्भिरपि चिन्तनीयम्। अग्रे कथ्यते कद्रीचि, कुत्सितम् अञ्चति इति कद्रीचि, किं शब्दस्य टेरद्र्यादेशः ङीलोपदीर्घः पूर्वत् एव भवन्ति इति भावः, वा न वा? अत्रापि सर्वापि प्रक्रिया पूर्वदेव अस्ति। कद्रीचि इति छन्दसि स्त्रियां बहुलम् इति वार्तिकगतः एष विशेषः भवति। इदानीं तृतीये एव पादे किञ्चित् अग्रे गच्छन्नस्ति ग्रन्थकारः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। साधमाद मूलं पश्यामश्चेत् साधमादस्थयोश्छन्दसि इति वर्तते सूत्रं। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सध इति अविभक्तिकः निर्देशः इति अग्रे वदिष्यति। माधस्थयोः
मादश्च स्थश्च मादस्थौ तयोः मादस्थयोः छन्दसि सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। एवं खलु। व्याख्याता कथयति सहस्य सध्रिः इत्यतः सहस्य इति वर्तते, अनुवृत्त्या लभ्यते। मादस्थ इत्येतयोः उत्तरपदयोः सहस्य सध इत्ययमादेशः स्यात् इति सूत्रार्थः उच्यमानः वर्तते। सध इति अविभक्तिको निर्देशः, मूलेपि उक्तं खलु सहस्य सधादेशः स्यात्। एवं खलु। कदा? मादस्थ इत्येतयोः उत्तरपदयोः सतोः इति भावः। सम्यक्। उदाहरणं पश्यामः। व्याख्याता इङ्गितं करोति सधमादे इति मूले पश्यामश्चेत् तत्र इन्द्रत्वात् इन्द्र त्वास्मिन् सधमादे इति। सह माद्यन्ति देवाः अस्मिन् इति सधमादो यज्ञ इति यज्ञविशेषः कश्चन। अतः मादशब्दे परतः सह इति शब्दस्य स्थाने प्रकृते सध इति आदेशः भवति इति भावः। केन सूत्रेण? सधमादस्थयोश्छन्दसि इत्यनेन। व्याख्याता किं कथयति? मदोनुपसर्गे इत्यपि प्राप्ते अजभ्यां स्त्रीखलनाः इति तद्बाधके ल्युटि हलश्चिति घ्निं। एवं खलु। क्व? सदमाध इत्यत्र किल सधमाद इत्यत्र सूत्रे मादित्यकारः उच्चारणार्थः तेन मादयतेः कुवन्तस्य मादिति यद्रूपं तत्रापि भवति। आत्वा बृहन्तो हरयो युज्यमाना अर्वागिन्द्रः सधमादो वहन्तु इति तत्र वेदवाक्यमपि उदाहरणत्वेन प्रदत्तम्। अस्तु, अग्रिमम् उदाहरणं पश्यामः। सोमः सधस्थम्। अत्रापि सः तिष्ठति इति सधस्थः इति विग्रहः। पश्यन्तु, व्याख्यात्रा उच्यमानः अस्ति। तर्हि सः इति उपपदे सति स्था धातोः अग्रे कथयति व्याख्याता आतोनुपसर्गे कः इति कः। आतो लोपिति चैतन्येन आकारस्य लोपश्च भवति। अतः सध स्थ विभक्तिकार्ये कृते सधस्थं तदेव सः स्थाने सध इति आदेशः सधमादस्थयोश्छन्दसि इत्यनेन सूत्रेण इति अत्रत्यः कश्चन विशेषः भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं दृश्यते पथि च छन्दसि इति। तत्र पथि इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। पथिन् इति शब्दस्य वयं जानीमः, पूर्वं विस्तरेण साधितमस्ति। च इति अव्ययपदं, छन्दसि इति च सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। एवं खलु। तत्र विभाषा पुरुषे इत्यतः विभाषा इत्यनुवर्तते। व्याख्यात्रा तु एतस्य सूत्रस्य व्याख्यानं परित्यक्तम्। अस्तु। कवञ्चोषण इत्यतः कवम् इत्यनुवर्तते। कापथ्यक्षयोः इत्यतः का इत्यनुवर्तते। कोः कर्तत्पुरुष इत्यतः कोः इत्यनुवर्तते। उत्तरपदे इत्यस्य च अधिकारः अलुगुत्तरपदे इत्यतः लभ्यते। कः सूत्रार्थः? मूले स्पष्टतया उक्तः। पथिशब्दे उत्तरपदे नाम उत्तरपदं पथिन् इति अपेक्षितम्। कोः कवङ्कादेशश्च नाम कु इत्येतस्य स्थाने कव इति अपि च क इति च आदेशः भवति इति भावः। पथि च छन्दसि। कः अर्थः? कानि उदाहरणानि? कवपथः, कापथः, कुपथः। सर्वत्र विग्रहः कथं? कुत्सितः पन्थाः इति। एवं खलु। बहुव्रीहि समासप्रसङ्गः अथवा कर्मधारयः। कुत्सितश्चासौ पन्थाश्च। कुत्सितः पन्थाः यस्मिन् यस्य वा इति बहुव्रीहिः। कुत्सितश्चासौ पन्थाश्च इति कर्मधारयोऽपि शक्यः।
तर्हि क्वचित् कव इति आदेशः, क्वचित् का इति आदेशः, क्वचित् च कु इति आदेशः। उक्तं खलु कोः कवं कादेशश्च, एवं खलु पतिशब्दे उत्तरपदे कोः कवं कादेशश्च, कवपथः कापथः कुपथः। बहुलप्रवृत्त्या कदाचित् नैव विभाषा इति आयाति खलु, अतः विकल्पेन अतः तत्र कुस्थाने कवादेशपक्षे कवपथः, ऋक्पूरब्धुः पथामानक्षे इत्यनेन समासान्तः अप्रत्ययः न विस्मर्तव्यः। कादेशपक्षे कापथः, यत्र एतद् आदेशद्वयमपि न भवति तत्र कुपथः इति इमानि उदाहरणानि अत्र यथायथम् अवगन्तव्यानि। विशेषः नास्ति, अध्येतारः स्वयम् अवगच्छेयुः इति कृत्वा ग्रन्थकारेण नाम व्याख्यात्रा इदं तत्र परित्यक्तं, न व्याख्यातम्। अस्तु, अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति साढ्यै, मूलं पश्यामश्चेत् साढ्यै साढ्वा साढेति निगमे इति भवति तत्र सूत्रं। तत्र साढ्यै साढ्वा एतदव्ययद्वयम्, अपि च साढ्यै साढ्वा साढ इत्यपि साढा इत्यपि अस्ति खलु, साढा तस्य अव्ययत्वं वा कीदृशः शब्दः अचिरेण ज्ञास्यते इति निगमे इति अव्ययपदं निगमे इति सप्तम्यन्तं पदं भवति। साढ्यै साढ्वा साढा एतानि रूपाणि निपात्यन्ते वेदविषये। निगमः नाम वेदः। व्याख्याता कथयति एते त्रयः निपात्यन्ते निगमे, एवं खलु। मूले किमुक्तं, सहेः क्त्वा प्रत्यये आद्यं द्वयं किं साढ्यै साढ्वा, सहेः क्त्वा प्रत्यये सति आद्यं द्वयं त्रीणि तृतीयं निपात्यते इति कथयति। व्याख्याता कथयति सहे क्त्वा प्रत्ययः इति पक्षे क्त्वा प्रत्ययस्य ध्यै आदेशश्च निपात्यते। क्व साढ्यै इत्यत्र सः ध्यै, तदनन्तरं होढः इत्यादिकं कृत्वा तदेव कथयति अग्रे। साढ्यै सहेः क्त्वा प्रत्ययस्य ध्यै इति च निपात्यते इति अध्याहृत्य तत्र अवगन्तव्यम्। अग्रे कथयति होढः ष्टुत्वं ढोढे लोपः ढ्रोपे पूर्वस्य दीर्घोणः इति च तत्र प्रवर्तते इति भावः। सम्यक्। ततः इति तु प्रथम उदाहरणद्वये उक्तम्। अग्रे किं साढा इत्यपि अस्ति खलु, तत्र नैव साढ्वा इत्यत्र कथयति ढत्वादिपूर्वत्। अस्तु, त्रीणि तृतीयं किं साढा, तत्र सः धातोः त्रीणि इदं निपात्यते। किं किं निपात्यते तत् कथयति व्याख्याता। त्रीणि तृतीयमिति त्रिचि त्वन्तोदात्तं स्यात् तथा भूरि चक्के इति मन्त्रे साढ्वा इत्युदात्तं पठ्यते तन्न सङ्गच्छेत इति भावः। सूत्रे इति शब्दः प्रकारार्थः, तेन निष्ठायामपि निपातनं बोध्यम्। आशाह्ळ अग्ने वृषभः, आशाह्ळ अग्ने वृषभ इत्यस्य कथनस्य किं प्रयोजनं नाम, अत्र तु साढ्यै साढ्वा साढा एते एव शब्दाः खलु निपातिताः वर्तन्ते इति भावः। आं, तत्र आशाह्ळ अग्ने वृषभः, मूले उदाहरणं द्रष्टव्यं। किं मरुद्भिः उग्रः पृतनासु साह्ळा, खलु। वस्तुतः अस्माभिः तत्र मूले किं साढ्वा इति दृश्यते खलु। ततः व्याख्याता किं कथयति, अचोर्मध्यस्थस्य डस्य ळः ढस्य ळहश्च प्रातिशाख्ये विहितः। विशिष्टा व्यवस्था अस्ति, एवं खलु। नाम एषा व्यवस्था प्रातिशाख्ये विहिता वर्तते। अत्र तु नोक्तम्, अत्र तु सूत्रे इमानि एव उदाहरणानि। कानि? साढ्यै साढ्वा साढः, परन्तु तथा वेदे दृश्यते। तत्र वेदे तत्र अचोर्मध्यस्थस्य डस्य
ढस्य च डस्य ळः ढस्य ळः इति च अतः किमुक्तं साळः इति मरुद्भिरुग्रः वृतनासु साळः एवम् उदाहरणम् उच्यमानं वर्तते। साढ्वा इत्यस्य एव एषः विषयः उच्यमानः अस्ति। ढस्य वस्तुतः उक्तं, तर्हि साढ्वा वा इति कुत्र गतः इत्यपि जिज्ञासा जायते खलु। आशाह्ल अग्ने वृषभः इति व्याख्यात्रा यदुच्यमानमस्ति तत्र अर्थविशेषे एव किमपि उच्यमानमस्ति वा इति भाति। एवं खलु इत्यस्ति। अग्रे किं द्वयोरिति आहहि न वस्तुतः ततः अपि पूर्वं यः प्रयोगः उक्तः खलु साळः इति, तद् साढः इति प्रयोगस्य विषये उच्यमानं वर्तते। न तु साढ्ही न तु साढ्वा, साढः इति अस्ति खलु, तत्र यः वर्तते अचोर्मध्ये सा इत्यत्र सकारात् परतः यः आकारः सः, सा हा इत्यत्र यः हकारात् परतः आकारः, साढः ढकारात् परतः आकारः, ततः मध्ये यः ढकारः तस्य स्थाने खलु ळः इति भवति इति उक्तं प्रातिशाख्ये। इति कृत्वा साळः इति उदाहरणं दत्तमस्ति। साढ्यै साढ्वा तु मूलकारेण प्रयुक्तं न दृश्यते। अस्तु, अग्रे किं कथयति आहहि। तत्र मूले आहहि इति नास्ति, आह एतदनन्तरं किञ्चित् असंहिता विधेया। आहहि नाम कथयति हि किं द्वयोरिति मूले पश्यामः। द्वयोश्चास्य स्वरयोर्मध्यमेत्य सम्पद्यते सडकारः ळकारः ळकारताम् एति स एव चास्य ढकारः सन्नूष्मणा सम्प्रयुक्त इति व्याख्याता अत्र कथयति। द्वयोरिति अस्य आचार्यस्य द्वयोः स्वरयोर्मध्ये डकारः ळकारतां सम्पद्यते, ऊष्मणा सम्प्रयुक्तः डकारः ळकारताम् एतीत्यन्वयः। अस्तु, नाम साळः इति प्रयोगस्य सिद्ध्यर्थं प्रातिशाख्यग्रन्थचर्चा अत्र मूले कृता अस्ति, नास्ति विशेषः, नाम प्रमाणं प्रदत्तम् अस्ति तावदेव। नाम प्रातिशाख्ये इत्थमित्थं वर्तते इति लक्ष्यानुरोधेनैव इदं सर्वम् इत्यस्ति विशेषः। अग्रिमं सूत्रं पश्यामः। सूत्रं भवति अग्रे छन्दसि च। छन्दसि इति सप्तम्यन्तं, छन्दस् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः पूर्वस्य दीर्घः अणः इत्यनुवर्तते। अष्टनः संज्ञायाम् इत्यतः अष्टनः इत्यनुवर्तते। संहितायाम् अलु उत्तरपदे इति च अधिकाराः अत्र लभ्यन्ते। अष्टन आत्वं स्यात् उत्तरपदे इति सूत्रार्थ उच्यते। अष्टन इति शब्दस्य आत्वं भवति उत्तरपदे परतः। अष्टापदी इति उदाह्रियते। अष्टौ पादाः अस्याः, बहुव्रीहि समासः। अष्टन् पाद एवं खलु। ततः प्रकृतसूत्रेण तत्र आत्वं द्रष्टुं व्याख्याता कथयति। पश्यन्तु, अष्टौ पादा अस्याः इति बहुव्रीहौ संख्यासु पूर्वस्य इति पादस्य लोपे कृते पादोऽन्यतरस्यामिति ङीप् किमायातम् अष्टन् पाद् इ एवं खलु। तथा संख्यासु पूर्वस्य वस्तुतः पादशब्दस्य लोपः यदि स्यात् अन्ते विद्यमानस्य अकारस्य लोपः भवति, परन्तु तथा नास्ति खलु। संख्यासु पूर्वस्य पादस्य लोपे कृते पादोऽन्यतरस्यामिति ङीप् इत्युच्यते। लोपः कृतः चेदपि पाद इत्यत्र विद्यमानः यः अन्ते अकारः अस्ति तस्य खलु लोपः भवति वा न वा। तत्र पकारात् परतः आकारः तथैव श्रूयते। अतः अष्टापादी इति स्यात्। पादोऽन्यतरस्यामित्यनेनात्वं कृतं तद् अष्टन् पद् इति जायते। तत्र अष्टन् इत्यत्र न लोपः प्रातिपदिकान्तस्थितेन
लोपः अपि च टकारोत्तरवर्तीयः अकारः तस्य छन्दसि चैत्यनेन आत्वे सति अथवा अष्टन् इति इत्यत्र यः नकारः तस्य आत्वं ततः दीर्घादिकं कृत्वा अष्टापदी इति स्यात्। परन्तु प्रकृते पादोन्यदृश्याम् इत्यनेन पादस्य लोपः तु उक्तः, क्षन्तव्यः, संख्यासु पूर्वस्य इत्यनेन पादस्य लोपः तु उक्तः, परन्तु पदादेशः कथं? पकारोत्तरवर्तीयः अकारः अस्ति, तस्य अकारस्य किं पादः, सत्यं, पादः पत् इत्यस्ति खलु, तेन पदादेशः अत्र अवगन्तव्यः इति मम भाति। अथवा प्रकारान्तरेण यदि मया दोषः उच्यमानः स्यात् तर्हि तद् द्रष्टव्यम्। अतः अष्टापदी इति रूपम् अत्र सिद्धं भवति। अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थितः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयीन् नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्थे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च वैदिकप्रक्रियायाम् अत्र अस्माकं क्रमे षष्ठस्य अध्यायस्य तृतीयः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।